न्यायमेत्यमया कर्म नित्यं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। न द्वेष्ट्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। न देहभृता सत्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागे सत्यागेत्यभिधीयते। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। इष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु संन्यासिनां क्वचित्। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणा। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। शरीरं मनोभिर्कर्म प्रारभ्यते नरः न्यायं वा विपरीतं वा पञ्चेते तस्य हेतवः। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। तत्रैवं सचिकर्तारमात्मानं केवलं त्वयः पश्यत्यकृतबुद्धित्वान् न स पश्यति दुर्मतिः। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते अथवापि शयमान् लोकान् न हन्ति न निबध्यते। नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। कर्म च ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधा कर्म संग्रहः। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुतान्यपि। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। सर्वभूतेष्वेनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। कृत्स्नमनेकस्मिन् कार्ये शक्तमहेतुकम् अतत्त्वार्थवदन पञ्चतत्तामसमुदाहृतम्। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। नियतं सङ्गरहितवरागद्वेषतः कृतम् अपरप्रेक्षुणा कर्म यत्तत् सात्विकमुच्यते। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। यत्तो कामेक्षुणा कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। बन्धं क्षयं हिंसा मनवेक्षा च पौरुषं मोहादारभ्यते कर्म तथा समुच्यते। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। मुक्तसङ्गरहं पादे धृत्युत्साहसमन्वितः सिद्धसिद्धोर्निर्विकारः कर्ता।